अथ द्विनवतितमः सर्गः। तत्सर्वमखिलेनाशु प्रस्थाप्य भरताग्रजः हयं लक्षणसम्पन्नं कृष्णसारं मुमोचः। ऋत्विग्भिर्लक्ष्मणं सार्धमश्वे च विनियुज्य च ततोऽभ्यगच्छत् काकुत्स्थः सहसैन्येन नैमिषम्। यज्ञवाटिं महाबाहुर्दृष्ट्वा परममद्भुतम् प्रहर्षमतुलं लेभे श्रीमानिति च सोऽब्रवीत्। नैमिषे वसतस्तस्य सर्व एव नराधिपाः आनिन्युरुपहारांश्च तान् रामः प्रत्यपूजयत्। अन्नपानादिवस्त्राणि सर्वोपकरणानि च भरतः सह शत्रुघ्नो नियुक्तो राजपूजने। वानराश्च महात्मानः सुग्रीवसहितास्तदा परिवेषणं च विप्राणां प्रयताः सम्प्रचक्रिरे। विभीषणश्च रक्षोभिर्बहुभिः सुसमाहितः ऋषीणामुग्रतपसां किंकरः समपद्यत। उपकार्या महार्हाश्च पार्थिवानां महात्मनां सानुगानां नरश्रेष्ठो व्याधिदेश महाबलः। एवं सुविहितो यज्ञो यश्वमेधो ह्यवर्तत लक्ष्मणेन सुगुप्ता सा हयचर्या प्रवर्तत। ईदृशं राजसिंहस्य यज्ञप्रवरमुत्तमं नान्यः शब्दो भवत्तत्र हयमेधे महात्मनः। छन्दतो देहि देहीति यावत् तुष्यन्ति याचकाः तावत् सर्वाणि दत्तानि क्रतुमुख्ये महात्मनः। विविधानि च गौडानि खाण्डवानि तथैव च न निःसृतं भवत्योष्ठात् वचनं यावदर्थिनाम्। तावद् वानररक्षोभिर्दत्तमेवाभ्यदृश्यत न कश्चिन्मलिनो वापि दीनो वाप्यथवा कृशः। तस्मिन् यज्ञवरे राज्ञो हृष्टपुष्टजनावृते ये च तत्र महात्मानो मुनयश्चिरजीविनः। नास्मरंस्तादृशं यज्ञं दानौघसमलङ्कृतं यः कृत्यवान् सुवर्णेन सुवर्णं लभते स्म सः। वित्तार्थी लभते वित्तं रत्नार्थी रत्नमेव च हिरण्यानां सुवर्णानां रत्नानामथ वाससाम्। अनिशं दीयमानानां राशिः समुपदृश्यते न शक्रस्य न सोमस्य यमस्य वरुणस्य च। ईदृशो दृष्टपूर्वो न एवमूचुस्तपोधनाः सर्वत्र वानरास्तस्थुः सर्वत्रैव च राक्षसाः। वासोधनान्नकामेभ्यः पूर्णहस्ताददुर्भृशम् ईदृशो राजसिंहस्य यज्ञः सर्वगुणान्वितः। संवत्सरमथो साग्रं वर्तते न च हीयते। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये उत्तरकाण्डे द्विनवतितमः सर्गः।
अथ 93तमः सर्गः। वर्तमाने तथा भूते यज्ञे च परमाद्भुते शशिष्या जगामाशु वाल्मीकिर्भगवान् ऋषिः। स दृष्ट्वा दिव्यसङ्काशम् यज्ञमद्भुतदर्शनम् एकान्तऋषिवानाम् चकार उटजांशुभान् शकटांश्च बहून् पूर्णान् फलमूलांश्च शोभनान् वाल्मीकिवाटे रुचिरे स्थापयन् विदूरतः। आसीत् सुपूजितो राज्ञा मुनिभिश्च महात्मभिः वाल्मीकिः सुमहातेजा न्यवसत् परमात्मवान्। स शिष्यानब्रवीत् धृष्टौ युवां गत्वा समाहितौ कृत्स्नं रामायणं काव्यं गायतां परया मुदा। ऋषिवाटेषु पुण्येषु ब्राह्मणा वसतेषु च रथ्यासु राजमार्गेषु पार्थिवानां गृहेषु च रामस्य भवनद्वारि यत्र कर्म च कुर्वते ऋत्विजामग्रतश्चैव तत्र गेयं विशेषतः। इमानि च फलान्यत्र स्वादूनि विविधानि च जातानि पर्वताग्रेषु आस्वाद्यास्वाद्य गायताम्। न यास्यथा श्रमं वत्सौ भक्षयित्वा फलान्यथ मूलानि च सुमृष्टानि न रागात् परिहास्यथः। यदि शब्दापयेद् रामः श्रवणाय महीपतिः ऋषीणामुपविष्टानां यथा योगं प्रवर्तताम्। दिवसे 20 सर्गा ज्ञेया मधुरया गिरा प्रमाणैर्बहुभिस्तत्र यथोद्दिष्टं मया पुरा। लोभश्चापि न कर्तव्यः स्वल्पोऽपि धनवाञ्छया किं धनेनाश्रमस्थानां फलमूलाशिनां सदा। यदि पृच्छेत् स काकुत्स्थो युवां कस्येति दारकौ वाल्मीकेरथशिष्यौ द्वौ ब्रूतमेवं नराधिपम्। इमास्तन्त्रीः सुमधुराः स्थानं वा पूर्वदर्शनं मूर्छयित्वा सुमधुरं गायतां विगतज्वरौ। आदिप्रभृति गेयं स्यान्न चावज्ञाय पार्थिवं पिता हि सर्वभूतानां राजा भवति धर्मतः। तद्युवां हृष्टमनसौ श्वः प्रभाते समाहितौ गायतं मधुरं गेयं तन्त्रीलयसमन्वितम्। इति सन्दिश्य बहुशो मुनिः प्राचेतसस्तदा वाल्मीकिः परमोदारस्तूष्णीमासीन् महामुनिः। सन्दिष्टौ मुनिना तेन तावुभौ मैथिलीसुतौ तथैव करभावेति निर्जग्मतुररिन्दमौ। तामद्भुतां तौ हृदये कुमारौ निवेश्य वाणी मृषिभाषितां तदा। समुत्सुकौ तौ सुखमूषदुर्निशां यथाश्विनौ भार्गवनीति संहिताम्। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये उत्तरकाण्डे 93तमः सर्गः।
अथ चतुर्नवतितमः सर्गः। तौ रजन्यां प्रभातायां स्नातौ हुतहुताशनौ यथोक्तमिषिणा पूर्वं सर्वं तत्रोपगायताम्। तां सशुश्राव काकुत्स्थः पूर्वाचार्य विनिर्मिताम् अपूर्वां पाठ्यजातिं च गेयेन समलङ्कृताम्। प्रमाणैर्बहुभिर्बद्धाम् तन्त्रीलय समन्विताम् बालाभ्यां राघवः श्रुत्वा कौतूहलपरोऽभवत्। अथ कर्मान्तरे राजा समाहूय महामुनीन् पार्थिवांश्च नरव्याघ्रः पण्डितान्नैगमांस्तथा पौराणिकान् शब्दविदो ये वृद्धाश्च द्विजातयः स्वराणां लक्षणज्ञांश्च उत्सुकान् द्विजसत्तमान् लक्षणज्ञांश्च गान्धर्वान् नैगमांश्च विशेषतः पादाक्षरसमासज्ञांश्छन्दस्सु परिनिष्ठितान् कलामात्रविशेषज्ञान् ज्योतिषे च परं गतान् क्रियाकल्पविदश्चैव तथा कार्यविशारदान् भाषाज्ञानिङ्गितज्ञांश्च नैगमांश्चाप्यशेषतः हेतूपचारकुशलान् हैतुकांश्च बहुश्रुतान् छन्दोविदः पुराणज्ञान् वैदिकान् द्विजसत्तमान् चित्रज्ञान् वृत्तसूत्रज्ञान् गीतनृत्यविशारदान् शास्त्रज्ञान् नीतिनिपुणान् वेदान्तार्थप्रबोधकान् एतान् सर्वान् समानीय गातारौ समवेशयत्। तेषां संवदतां तत्र श्रोत्रीणां हर्षवर्धनं गेयं प्रचक्रतुस्तत्र ताबुभौ मुनितारकौ। ततः प्रवृत्तं मधुरं गान्धर्वमतिमानुषं न च तृप्तिं ययुः सर्वे श्रोतारो गेयसम्पदा। हृष्टा मुनिगणाः सर्वे पार्थिवाश्च महौजसः पिबन्त इव चक्षुर्भिः पश्यन्ति स्म मुहुर्मुहुः। ऊचुः परस्परं चेदं सर्व एव समाहिताः उभौ रामस्य सदृशौ बिम्बाद् बिम्बमिवोत्थितौ। जटिलौ यदि न स्यातां न बल्कलधरौ यदि विशेषं नाधिगच्छामो गायतो राघवस्य च। एवं प्रभाषमाणेषु पौरजानपदेषु च प्रवृत्तमादितः पूर्व सर्गं नारददर्शितम्। ततः प्रभृति सर्गांश्च यावद्विंशत्यगायताम् ततोपराह्नसमये राघवः समभाषत। श्रुत्वा 20 सर्गांस्तान् भ्रातरं भ्रातृवत्सल 18 सहस्राणि सुवर्णस्य महात्मनोः। प्रयच्छ शीघ्रं काकुत्स्थ यदन्यदभिकाङ्क्षितम् ददौ स शीघ्रं काकुत्स्थो बालयोर्वै पृथक् पृथक्। दीयमानं सुवर्णं तु नागृह्णीतां कुशीलवौ
ऊचतुश्च महात्मानौ किमनेनेति विस्मितौ वन्येन फलमूलेन निरतौ वनवासिनौ सुवर्णेन हिरण्येन किं करिष्यावहे वने तथा तयोः प्रब्रुवतोः कौतूहलसमन्विताः श्रोतारश्चैव रामश्च सर्व एव सुविस्मिताः तस्य चैवागमं रामः काव्यस्य श्रोतुमुत्सुकः पप्रच्छतौ महातेजा स्ताबुभौ मुनिधारकौ किं प्रमाणमिदं काव्यं का प्रतिष्ठा महात्मनः कर्ता काव्यस्य महतः क्व चासौ मुनिपुङ्गवः पृच्छन्तं राघवं वाक्य मूचतुर्मुनिधारकौ वाल्मीकिर्भगवान् कर्ता सम्प्राप्तो यज्ञसंविधम् येनेदं चरितं तुभ्यमशेषं सम्प्रदर्शितम् सन्निबद्धं हि श्लोकानां चतुर्विंशत्सहस्रकम् उपाख्यानशतं चैव भार्गवेण तपस्विना आदिप्रभृति वै राजन् पञ्चसर्गशतानि च काण्डानि षट्कृतानीह सोत्तराणि महात्मना कृतानि गुरुणास्माक मृषिणा चरितं तव प्रतिष्ठा जीवितं यावत् तावत् सर्वस्य वर्तते यदि बुद्धि कृता राजन् श्रवणाय महारथ कर्मान्तरे क्षणीभूत स्तच्छृणुष्व सहानुजः बाढमित्यब्रवीद् रामः स्तौ चानुज्ञाप्य राघवम् प्रहृष्टौ जग्मतुः स्थानं यत्रास्ते मुनिपुङ्गवः रामोऽपि मुनिभिः सार्धं पार्थिवैश्च महात्मभिः श्रुत्वा तद्गीतिमाधुर्यं कर्मशालामुपागमत् शुश्रावतत्ताललयोपपन्नम् सर्गान्वितं सुस्वर शब्दयुक्तम् तन्त्रीलय व्यञ्जन योगयुक्तम् कुशीलवाभ्यां परिगीयमानम् इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये उत्तरकाण्डे 94तमः सर्गः। अथ 95तमः सर्गः। रामो बहून्यहान्येव तद्गीतं परमं शुभम् शुश्रावमुनिभिः सार्धं पार्थिवैः सह वानरैः तस्मिन् गीते तु विज्ञाय सीतापुत्रौ कुशीलवौ तस्याः परिषदो मध्ये रामो वचनमब्रवीत् दूतान् शुद्ध समाचारा नाहूयात्ममनीषया मद्वचो ब्रूत गच्छध्व मितो भगवतोऽन्तिके यदि शुद्ध समाचारा यदि वा भीतकल्मषा करोत्विहात्मनः शुद्धि मनुमान्य महामुनिम् छन्दं मुनेश्च विज्ञाय सीतायाश्च मनोगतं प्रत्ययं दातु कामाय
स्ततः शंशत मे लघु। श्वः प्रभाते तु शपथम् मैथिली जनकात्मजा करोतु परिषन्मध्ये शोधनार्थं ममैव च। श्रुत्वा तु राघवस्यैतत् वचः परममद्भुतम् दूताः सम्प्रययुर्बाढम् यत्र वै मुनिपुङ्गवः। ते प्रणम्य महात्मानम् ज्वलन्तममितप्रभम् ऊचुस्ते रामवाक्यानि मृदूनि मधुराणि च। तेषां तद्भाषितं श्रुत्वा रामस्य च मनोगतम् विज्ञाय सुमहातेजा मुनिर्वाक्यमथाब्रवीत्। एवं भवतु भद्रं वो यथा वदति राघवः तथा करिष्यते सीता दैवतं हि पतिः स्त्रियाः। तथोक्ता मुनिना सर्वे राजदूता महौजसम् प्रत्येत्य राघवं सर्वं मुनिवाक्यं बभाषिरे। ततः प्रहृष्टः काकुत्स्थः श्रुत्वा वाक्यं महात्मना ऋषींस्तत्र समेतांश्च राज्ञश्चैवाभ्यभाषत। भगवन्तः सशिष्या वै सानुगाश्च नराधिपा पश्यन्तु सीताशपथम् यश्चैवान्योऽपि काङ्क्षते। तस्य तद्वचनं श्रुत्वा राघवस्य महात्मना सर्वेषां ऋषिमुख्यानां साधुवादो महानभूत्। राजानश्च महात्मानं प्रशंसन्ति स्म राघवम् उपपन्नं नरश्रेष्ठ त्वय्येव भुवि नान्यतः। एवं विनिश्चयं कृत्वा श्वोभूत इति राघवः विसर्जयामास तदा सर्वांस्तान् शत्रुसूदनः। इति सम्प्रविचार्य राजसिंहः श्वोभूते शपथस्य निश्चयम्। विससर्ज मुनीन् नृपांश्च सर्वान् स महात्मा महतो महानुभावः। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये उत्तरकाण्डे 95तमः सर्गः। अथ 96तमः सर्गः। तस्यां रजन्यां व्युष्टायां यज्ञवाटं गतो नृपः ऋषीन् सर्वान् महातेजाः शब्दापयति राघवः। वसिष्ठो वामदेवश्च जावालिरथ काश्यपः विश्वामित्रो दीर्घतमा दुर्वासाश्च महातपाः। पुलस्त्योऽपि तथा शक्तिर्भार्गवश्चैव वामनः मार्कण्डेयश्च दीर्घायुर्मौद्गल्यश्च महायशाः। गर्गश्च च्यवनश्चैव शतानन्दश्च धर्मवित् भरद्वाजश्च तेजस्वी अग्निपुत्रश्च सुप्रभः। नारदः पर्वतश्चैव गौतमश्च महायशाः कात्यायनः सुयज्ञश्च यगस्त्यस्तपसां निधिः। एते चान्ये च बहवो मुनयः संशितव्रताः
कौतूहल समाविष्टाः सर्व एव समागता राक्षसाश्च महावीर्या वानराश्च महाबलाः सर्व एव समाजग्मुर्महात्मानः कुतूहलात् क्षत्रिया ये च शूद्राश्च वैश्याश्चैव सहस्रशः नानादेशगताश्चैव ब्राह्मणाः शंसितव्रताः ज्ञाननिष्ठाः कर्मनिष्ठाः योगनिष्ठास्तथा परे सीता शपथवीक्षार्थं सर्व एव समागताः तदा समागतं सर्वमश्मभूतमिवाचलं श्रुत्वा मुनिवरस्तोर्णं ससीतः समुपागमत् तं ऋषिं पृष्ठतः सीता अन्वगच्छदवाङ्मुखी कृताञ्जलिर्बाष्पकला कृत्वा रामं मनोगतम् तां दृष्ट्वा श्रुतिमायान्तीं ब्रह्माणमनुगामिनीं वाल्मीकेः पृष्ठतः सीतां साधुवादो महानभूत् ततो हलहला शब्दः सर्वेषामेव माबभौ दुःखजन्म विशालेन शोकेनाकुलितात्मनाम् साधु रामेति केचित्तु साधु सीतेति चापरे उभावेव च तत्रान्ये प्रेक्षकाः सम्प्रचुक्रुषुः ततो मध्ये जनौहस्य प्रविश्य मुनिपुङ्गवः सीता सहायो वाल्मीकि रीति होवाच राघवम् इयं दाशरथे सीता सुब्रता धर्मचारिणी अपवादात् परित्यक्ता ममाश्रम समीपतः लोकापवादभीतस्य तव राम महाव्रत प्रत्ययं दास्यते सीता तामनुज्ञातुमर्हसि इमौ तु जानकी पुत्रा बुभौ च यमजातकौ सुतौ तवैव दुर्धर्षौ सत्यमेतद्ब्रवीमि ते प्रचेतसोऽहं दशमः पुत्रो राघवनन्दन न स्मराम्यनृतं वाक्य मिमौ तु तव पुत्रकौ बहुवर्षसहस्राणि तपश्चर्या मया कृता नोपाश्नीयां फलं तस्या दुष्टेयं यदि मैथिली मनसा कर्मणा वाचा भूतपूर्वं न किल्बिषम् तस्याहं फलमश्नामि अपापा मैथिली यदि अहं पञ्चसु भूतेषु मनःषष्ठेषु राघव विचिन्त्य सीता शुद्धेति जग्राह वन निर्झरे इयं शुद्ध समाचारा अपापा पतिदेवता लोकापवादभीतस्य प्रत्ययं तव दास्यति तस्मादियं नरवरात्मज शुद्ध भावा दिव्येन दृष्टिविषयेण मया प्रविष्टा लोकापवादकलुषीकृतचेतसाया त्यक्ता त्वया प्रियतमा विदितापि शुद्धा इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे 96तमः सर्गः। अथ 97तमः सर्गः। वाल्मीकिनैव मुक्तस्तु राघवः प्रत्यभाषत
प्राञ्जलिर्जगतो मध्ये दृष्ट्वा ताम्बरवर्णिनीम् एवमेतन्महाभाग यथा वदसि धर्मवित् प्रत्ययस्तु मम ब्रह्मंस्तव वाक्यैरकल्मषैः प्रत्ययश्च पुरावृत्तो वैदेह्याः सुरसन्निधौ शपथश्च कृतस्तत्र तेन भीष्म प्रवेशिता लोकापवादो बलवान् येन त्यक्ता हि मैथिली सेयं लोकभयात् ब्रह्मन्न पापेत्यभिजानता परित्यक्ता मया सीता तद्भवान् क्षन्तुमर्हति जानामि चेमौ पुत्रौ मे यमजातौ कुशीलभौ शुद्धायां जगतो मध्ये मैथिल्यां प्रीतिरस्तु मे अभिप्रायं तु विज्ञाय रामस्य सुरसत्तमाः सीतायाः शपथे तस्मिन् महेन्द्राद्या महौजसः पितामहं पुरस्कृत्य सर्व एव समागताः आदित्या बसवो रुद्रा विश्वे देवा मरुद्गणाः साध्याश्च देवाः सर्वे च परमर्षयः नागाः सुपर्णाः सिद्धाश्च ते सर्वे हृष्टमानसाः सीता शपथ सम्भ्रान्ताः सर्व एव समागताः दृष्ट्वा देवान् ऋषींश्चैव राघवः पुनरब्रवीत् प्रत्ययो मे सुरश्रेष्ठ ऋषिवाक्यैरकल्मषैः शुद्धायां जगतो मध्ये वैदेह्यां प्रीतिरस्तु मे ततो वायुः शुभः पुण्यो दिव्यगन्धो मनोरमः तं जनौघं सुरश्रेष्ठो लादयामास सर्वतः तमद्भुतमिवाचिन्त्यम् निरीक्षन्त समाहिताः मानवाः सर्वराष्ट्रेभ्यः पूर्वं कृतयुगे यथा सर्वान् समागतान् दृष्ट्वा सीता काषायवासिनी अब्रवीत् प्राञ्जलिर्वाक्य मधो दृष्टिरवाङ्मुखी यथाहं राघवादन्यं मनसापि न चिन्तये तथा मे माधवी देवी विवरं दातुमर्हसि मनसा कर्मणा वाचा यथा रामं समर्चये तथा मे माधवी देवी विवरं दातुमर्हसि यथैतत् सत्यमुक्तं मे वेद्मि रामात् परं न च तथा मे माधवी देवी विवरं दातुमर्हसि तथा शपन्त्यां वैदेह्यां प्रादुरासीत् तदद्भुतं भूतलादुत्थितं दिव्यं सिंहासनमनुत्तमम् ध्रियमाणशिरोभिस्तु नागैरमितविक्रमैः दिव्यं दिव्येन वपुषा दिव्यरत्नविभूषितैः तस्मिंस्तु धरणी देवी बाहुभ्यां गृह्यमैथिलीं स्वागतेनाभिनन्द्यैना मासने चोपवेशयत् तामासनगतां दृष्ट्वा प्रविशन्तीं रसादलम् पुष्पवृष्टिरविच्छिन्ना दिव्या सीतामवाकिरत् साधुकारश्च सुमहान् देवानां सहसोत्थितः
साधु साध्विति वै सीते यस्मात् शीलमीदृशम् एवं बहुविधा वाचो ह्यन्तरिक्षगताः सुराः व्याजर्हुर्हृष्टमनसो दृष्ट्वा सीता प्रवेशनम् यज्ञवाटगताश्चापि मुनयः सर्व एव ते राजानश्च नरव्याघ्रा विस्मयान्नोपरेमिरे अन्तरिक्षे च भूमौ च सर्वे स्थावरजङ्गमाः दानवाश्च महाकायाः पाताले पन्नगाधिपाः केचिद् विनेदुः संहृष्टाः केचिद् ध्यानपरायणाः केचिद् रामं निरीक्षन्ते केचित् सीतामचेतसः सीता प्रवेशनं दृष्ट्वा तेषामासीत् समागमः तन्मुहूर्तमिवात्यर्थं समं सम्मोहितं जगत् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे 97तमः सर्गः। अथ 98तमः सर्गः। रसातलं प्रविष्टायां वैदेह्यां सर्ववानराः चुक्रुषुः साधु साध्वीति मुनयो रामसन्निधौ दण्डकाष्ठमवष्टभ्य बाष्पव्याकुलिते क्षणः अवाक्षिरादीनमना रामो इहासीत् सुदुःखितः स रुदित्वा चिरं कालं बहुशो बाष्पमुत्सृजन् क्रोधशोकसमाविष्टो रामो वचनमब्रवीत् अभूतपूर्वं शोकं मे मनः स्प्रष्टुमिवेच्छति पश्यतो मे यथा नष्टा सीता श्रीरिव रूपिणी सादर्शनं पुरा सीता लङ्कां पारे महोदधे ततश्चापि मया नीता किं पुनर्वसुधातलात् वसुधे देवि भवति सीता निर्यात्यतां मम दर्शयिष्यामि वारोषं यथा मामवगच्छसि कामं श्वश्रूर्ममैव त्वं त्वत्सकाशात् तु मैथिली कर्षता फालहस्तेन जनकेनोद्धृता पुरा तस्मान्निर्यात्यतां सीतां विवरं वा प्रयच्छ मे पाताले नागपृष्ठे वा वसेयं सहितस्तया आनयत्वं हितां सीतां मत्तोऽहं मैथिलीकृते न मे दास्यसि चेत् सीतां यथा रूपां महीतले सपर्वतवनां कृष्णां विधमिष्यामि ते स्थितिं नाशयिष्याम्यहं भूमिं सर्वमापो भवन्त्विह एवं ब्रुवाणे काकुत्स्थे क्रोधशोकसमन्विते ब्रह्मासुरगणैः सार्धमुवाच रघुनन्दनम् राम राम न सन्तापं कर्तुमर्हसि सुब्रत स्वरत्वं पूर्वकं भावं मन्त्रं चामित्रकर्षण न खलु त्वां महाबाहो स्मारयेयमनुत्तमम् इमं मुहूर्तं दुर्धर्ष स्मरत्वं जन्म वैष्णवम् सीता हि विमला साध्वी तव पूर्वपरायणा नागलोकं सुखं प्रायात्
त्वदाश्रय तपोबलात् स्वर्गे ते संगमो भूयो भविष्यति न संशयः अस्यास्तु परिषन्मध्ये यद्ब्रवीमि निबोध तत् एतदेव हि काव्यं ते काव्यानामुत्तमं श्रुतं सर्वं विस्तरतो राम व्याख्यास्यति न संशयः जन्म प्रभृति ते वीर सुख दुःखोपसेवनं भविष्यदुत्तरं चेह सर्वं वाल्मीकिना कृतम् आदिकाव्यमिदं राम त्वयि सर्वं प्रतिष्ठितं नैहन्योर्हति काव्यानां यशोभाग्राघवाद्रिते श्रुतं ते पूर्वमेतद्धि मया सर्वं सुरैः सह दिव्यमद्भुतरूपं च सत्यवाक्यमनावृतम् सत्वं पुरुषशार्दूल धर्मेण सुसमाहितः शेषं भविष्यं काकुत्स्थ काव्यं रामायणं शृणु उत्तरं नाम काव्यस्य शेषमत्र महायशः तच्छृणुष्व महातेज ऋषिभिः सार्धमुत्तमम् न खल्वन्येन काकुत्स्थ श्रोतव्यमिदमुत्तमम् परमो ऋषिणा वीर त्वयैव रघुनन्दन एतावदुक्त्वा वचनं ब्रह्मा त्रिभुवनेश्वरः जगाम त्रिदिवं देवो देवैः सह सबान्धवैः ये च तत्र महात्मानः ऋषयो ब्राह्मलौकिकाः ब्रह्मणा समनुज्ञाता न्यवर्तन्त महौजसः उत्तरं श्रोतुमनसो भविष्यं यच्च राघवे ततो रामः शुभां वाणीं देवदेवस्य भाषिताम् श्रुत्वा परमतेजस्वी वाल्मीकिमिदमब्रवीत् भगवन् श्रोतुमनसा ऋषयो ब्राह्मलौकिकाः भविष्यदुत्तरं यन्मे श्वोभूते सम्प्रवर्तताम् एवं विनिश्चयं कृत्वा सम्प्रगृह्य कुशीलवौ तं जनौघं विसृज्याथ पर्णशालामुपागमत् तामेव शोचतः सीता सा व्यतीता च शर्वरी इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे 98तमः सर्गः। अथ 59तमः सर्गः। रजन्यां तु प्रभातायां समानीय महामुनीन् गीयतामभिशङ्काभ्यां रामः पुत्राबुवाचः। ततः समुपविष्टेषु महर्षिषु महात्मसु भविष्यदुत्तरं काव्यं जगतुस्तौ कुशीलवौ। प्रविष्टायां तु सीतायां भूतलं सत्यसम्पदा तस्यावसाने यज्ञस्य रामः परमदुर्मनाः। अपश्यमानो वैदेहीं मेने शून्यमिदं जगत् शोकेन परमायस्तो न शान्तिं मनसागमत्। विसृज्य पार्थिवान् सर्वा नृक्षवानरराक्षसान् जनौघं विप्रमुख्यानां वित्तपूर्वं विसृज्य च। एवं समाप्य यज्ञं तु विधिवत् स तु राघव ततो विसृज्य तान् सर्वान्
रामो राजीवलोचनः हृदि कृत्वा तदा सीता मयोध्यां प्रविवेशः इष्टयज्ञो नरपतिः पुत्रद्वय समन्वितः न सीतायाः परां भार्यां बभ्रे स रघुनन्दनः यज्ञे यज्ञे च पत्न्यर्थं जानकी काञ्चनी भवतु 10 वर्ष सहस्राणि बाजिमेधानथा करोत् वाजपेयान् 10 गुणांस्तथा बहुसुवर्णकान् अग्निष्टोमातिरात्राभ्यां गोसवैश्च महाधनैः ईजे क्रतुभिरन्यैश्च स श्रीमानाप्तदक्षिणैः एवं सकालः सुमहान् राज्यस्थस्य महात्मनः धर्मे प्रयतमानस्य व्यतीयाद् राघवस्य च ऋक्षवानररक्षांसि स्थिता रामस्य शासने अनुरञ्जन्ति राजानो यहन्यहनि राघवम् काले वर्षति पर्जन्यः सुभिक्षं विमलादिशः हृष्टपुष्टजनाकीर्णं पुरं जनपदास्तथा नाकाले म्रियते कश्चिन् न व्याधिः प्राणिनां तथा नानर्थो विद्यते कश्चिद् रामे राज्यं प्रशासते अथ दीर्घस्य कालस्य राजमाता यशस्विनी पुत्रपौत्रैः परिवृता कालधर्ममुपागमत् अन्वियाय सुमित्रा च कैकेयी च यशस्विनी धर्मं कृत्वा बहुविधं त्रिदिवे पर्यवस्थिता सर्वाः प्रमुदिताः स्वर्गे राज्ञा दशरथेन च समागता महाभागाः सर्वधर्मं च लेविरे तासां रामो महादानं काले काले प्रयच्छति मातॄणामविशेषेण ब्राह्मणेषु तपस्विषु पित्र्याणि ब्रह्मरत्नानि यज्ञान् परमदुस्तरान् चकार रामो धर्मात्मा पितॄन् देवान् विवर्धयन् एवं वर्षसहस्राणि बहून्यथ ययुः सुखम् यज्ञैर्बहुविधं धर्मं वर्धयानस्य सर्वदा इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये उत्तरकाण्डे 19तमः सर्गः। अथ 100तमः सर्गः। कस्यचित्त्वथ कालस्य युधाजित् केकयो नृपः स्वगुरुं प्रेषयामास राघवाय महात्मने गार्ग्यमङ्गिरसः पुत्रं ब्रह्मर्षिममितप्रभं 10 चाश्वसहस्राणि प्रीतिदानमनुत्तमम् कम्बलानि च रत्नानि चित्रवस्त्रमथोत्तमम् रामाय प्रददौ राजा शुभान्याभरणानि च श्रुत्वा तु राघवो धीमान् महर्षिं गार्ग्यमागतम् मातुलस्याश्वपतिनः प्रहितं तन्महाधनम् प्रत्युद्गम्य च काकुत्स्थः क्रोशमात्रं सहानुजः गार्ग्यं सम्पूजयामास यथा शक्रो बृहस्पतिम् तथा सम्पूज्य तमृषिं तद्धनं प्रतिगृह्य च
पृष्ट्वा प्रतिपदं सर्वं कुशलं मातुलस्य च उपविष्टं महाभागं रामः प्रष्टुं प्रचक्रमे किमाह मातुलो वाक्यं यदर्थं भगवानिह प्राप्तो वाक्यविदां श्रेष्ठ साक्षादिव बृहस्पति रामस्य भाषितं श्रुत्वा महर्षिः कार्यविस्तरम् वक्तुमद्भुतशङ्काशं राघवायोपचक्रमे मातुलस्ते महाबाहो वाक्यमाह नरर्षभः युधाजित् प्रीतिसंयुक्तं श्रूयतां यदि रोचते अयं गन्धर्वविषयः फलमूलोपशोभितः सिन्धोरुभयतः पार्श्वे देशः परमशोभनः तं च रक्षन्ति गन्धर्वाः सायुधा युद्धकोविदाः शैलूषस्य सुता वीर तिस्रः कोट्यो महाबलाः तान् विनिर्जित्य काकुस्थ गन्धर्वनगरं शुभम् निवेशय महाबाहो स्वे पुरे सुसमाहिते अन्यस्य न गतिस्तत्र देशः परमशोभनः रोचतां ते महाबाहो नाहं त्वामहितं वदे तच्छ्रुत्वा राघवः प्रीतो महर्षेर्मातुलस्य च उवाच बाढमित्येव भरतं चान्ववैक्षत सोऽब्रवीद राघवः प्रीतः साञ्जलिप्रग्रहो द्विजम् इमौ कुमारौ तं देशं ब्रह्मर्षे विचरिष्यतः भरतस्यात्मजौ वीरौ तक्षः पुष्कल एव च मातुलेन सुगुप्तौ तु धर्मेण सुसमाहितौ भरतं चाग्रतः कृत्वा कुमारौ सबलानुगौ निहत्य गन्धर्वसुतान् द्वे पुरे विभजिष्यतः निवेश्यते पुरवरे आत्मजौ सन्निवेश्य च आगमिष्यति मे भूयः सकाशमतिधार्मिकः ब्रह्मर्षिमेव मुक्त्वा तु भरतं सबलानुगम् आज्ञापयामास तदा कुमारौ चाभ्यषेचयत् नक्षत्रेण च सौम्येन पुरस्कृत्याङ्गिरः सुतन् भरतः सह सैन्येन कुमाराभ्यां विनिर्ययौ सा सेना शक्रयुक्तेव नगरान् निर्ययावथ राघवानुगता दूरं दुराधर्षासुरैरपि मांसाशिनश्च ये सत्त्वा रक्षांसि सुमहान्ति च अनुजग्मुर्हि भरतं रुधिरस्य पिपासया भूतग्रामाश्च बहवो मांसभक्षाः सुदारुणाः गन्धर्वपुत्रमांसानि भोक्तुकामाः सहस्रशः सिंहव्याघ्रबराहाणां खेचराणां च पक्षिणां बहूनि वै सहस्राणि सेनाया ययुरग्रतः अध्यर्धमासमुषिता पथि सेना निरामया हृष्टपुष्टजनाकीर्णा केकयं समुपागमत्। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये उत्तरकाण्डे 100तमः सर्गः। अथ एकाधिकशततमः
तच्चोद्योऽधिकशततमः सर्गः। श्रुत्वा सेनापतिं प्राप्तं भरतं केकयाधिपः युधाजित् गार्ग्यसहितं परां प्रीतिमुपागमत्। स निर्ययौ जनौघेन महता केकयाधिपः त्वरमाणो विचक्राम गन्धर्वान् कामरूपिणः। भरतश्च युधाजिच्च समेतौ लघुविक्रमैः गन्धर्वनगरं प्राप्तौ सबलौ सपदानुगौ। श्रुत्वा तु भरतं प्राप्तं गन्धर्वास्ते समागताः योद्धुकामा महावीर्या व्यनदंस्ते समन्ततः। ततः समभवद्युद्धं तुमुलं लोमहर्षणं सप्तरात्रं महाभीमं न चान्यतरयोर्जयः। खड्गशक्तिधनुर्ग्राः नद्यः शोणितसंश्रवाः नृकलेवरवाहिन्यः प्रवृत्ताः सर्वतो दिशम्। ततो रामानुजः क्रुद्धः कालस्यास्त्रं सुदारुणं संवर्तं नाम भरतो गन्धर्वेष्वभ्यचोदयत्। ते बद्धाः कालपाशेन संवर्तेन विदारिताः क्षणेनाभिहतास्तेन तिस्रः कोट्यो महात्मना। तद्युद्धं तादृशं घोरं न स्मरन्ति दिवौकसः निमेषान्तरमात्रेण तादृशानां महात्मनाम्। हतेषु तेषु सर्वेषु भरतः केकयीसुतः निवेशयामास तदा समृद्धे द्वे पुरोत्तमे। तक्षं तक्षशिलायां तु पुष्कलं पुष्कलावते गन्धर्वदेशे रुचिरे गान्धारविषये च सः। धनरत्नौघसङ्कीर्णे काननैरुपशोभिते अन्योन्यसङ्घर्षकृते स्पर्धया गुणविस्तरैः। उभे सुरुचिरप्रख्ये व्यवहारैरकिल्बिषैः उद्यानयानसम्पूर्णे सुविभक्तान्तरापणे। उभे पुरवरे रम्ये विस्तरैरुपशोभिते गृहमुख्यैः सुरुचिरैर्विमानैर्बहुभिर्वृते। शोभिते शोभनीयैश्च देवायतनविस्तरैः तालैस्तमालैस्तिलकैर्बकुलैरुपशोभिते। निवेश्य पञ्चभिर्वर्षैर्भरतो राघवानुजः पुनरायान्महाबाहु रयोध्यां केकयीसुतः। सोऽभिवाद्य महात्मानं साक्षाद्धर्ममिवापरं राघवं भरतः श्रीमान् ब्रह्माणमिव वासवः। शशंस च यथावृत्तं गन्धर्ववधमुत्तमं निवेशनं च देशस्य श्रुत्वा प्रीतोऽस्य राघवः। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये उत्तरकाण्डे 1,000 सर्गः। अथ 2,000 सर्गः। तच्छ्रुत्वा हर्षमापेदे राघवो भ्रातृभिः सह वाक्यं चाद्भुतसङ्काशं भ्रातॄन् प्रोवाच राघवः। इमौ कुमारौ सौमित्रे तव धर्मविशारदौ
अंगदश्चंद्रकेतुश्च राज्यार्थे दृढविक्रमौ इमौ राज्येऽभिषेक्ष्यामि देशः साधु विधीयताम् रमणीयो ह्यसंवादो रमेतां यत्र धन्विनौ न राज्ञां यत्र पीडा स्यान्नाश्रमाणां विनाशनम् स्वदेशो दृश्यतां सौम्य नापराध्यामहे यथा तथोक्तवति रामेतु भरतः प्रत्युवाच अयं कारुपथो देशो रमणीयो निरामयः निवेश्यतां तत्र पुरा मंगदस्य महात्मनः चंद्रकेतोः सुरुचिरं चंद्रकान्तं निरामयम् तद्वाक्यं भरतेनोक्तं प्रतिजग्राह राघवः तं च कृत्वा वशे देश मंगदस्य न्यवेशयत् अंगदीया पुरी रम्या प्यंगदस्य निवेशिता रमणीया सुगुप्ता च रामेणाक्लिष्टकर्मणा चंद्रकेतोश्च मल्लस्य मल्लभूम्यां निवेशिता चंद्रकान्तेति विख्याता दिव्या स्वर्गपुरी यथा ततो रामः परां प्रीतिं लक्ष्मणो भरतस्तथा ययुर्युद्धे दुराधर्षा अभिषेकं च चक्रिरे अभिषिच्य कुमारौ द्वौ प्रस्थाप्य सुसमाहितौ अंगदं पश्चिमां भूमिं चंद्रकेतुमुदङ्मुखम् अंगदं चापि सौमित्रिर्लक्ष्मणोऽनुजगामः चंद्रकेतोस्तु भरतः पार्ष्णिग्राहो बभूवः लक्ष्मणस्त्वङ्गदीयायां संवत्सरमतोषितः पुत्रे स्थिते दुराधर्षे अयोध्यां पुनरागमत् भरतोऽपि तथैवोष्य संवत्सरमतोऽधिकम् अयोध्यां पुनरागम्य रामपादाबुपास्तसः उभौ सौमित्रिभरतौ रामपादावनुव्रतौ कालं गतमपि स्नेहान्न जज्ञातेति धार्मिकौ एवं वर्षसहस्राणि दश तेषां ययुस्तदा धर्मे प्रयतमानानां पौरकार्येषु नित्यदा विहृत्य कालं परिपूर्णमानसाः श्रियावृता धर्मपुरे च संस्थिताः त्रयः समिद्धाहुतिदीप्ततेजसो हुताग्नयः साधु महाध्वरे त्रयः। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये उत्तरकाण्डे 2,000तमः सर्गः। अथ 3,000तमः सर्गः। कस्यचित्त्वथ कालस्य रामे धर्मपरे स्थिते कालस्तापसरूपेण राजद्वारमुपागमत् सोऽब्रवील्लक्ष्मणं वाक्यं धृतिमन्तं यशस्विनं मां निवेदय रामाय सम्प्राप्तं कार्यगौरवात्। दूतो ह्यति बलस्याहं महर्षेरमितौजसः रामं दिदृक्षुरायातः कार्येण हि महाबलः। तस्य तद्वचनं श्रुत्वा सौमित्रिस्त्वरयान्वितः न्यवेदयत रामाय
तापसं तं समागतम् जयस्व राजधर्मेण उभौ लोकौ महाद्युते दूतस्त्वां द्रष्टुमायातस्तपसा भास्कर प्रभः तद्वाक्यं लक्ष्मणोक्तं वै श्रुत्वा राम उवाच प्रवेश्यतां मुनिस्तात महौजास्तस्य वाक्यधृक् सौमित्रिस्तु तथेत्युक्त्वा प्रावेशयत तं मुनिं ज्वलन्तमिव तेजोभिः प्रदहन्तमिवांशुभिः सोऽभिगम्य रघुश्रेष्ठं दीप्यमानं स्वतेजसा ऋषिर्मधुरया वाचा वर्धस्वेत्याह राघवम् तस्मै रामो महातेजः पूजामर्घ्य पुरोगमाम् ददौ कुशलमभ्यग्रम् प्रष्टुं चैवोपचक्रमे पृष्टश्च कुशलं तेन रामेण बदताम्बर आसने काञ्चने दिव्ये निशसाद महायशाः तमुवाच ततो रामः स्वागतं ते महामते प्रापयास्य च वाक्यानि यतो दूतस्त्वमागतः चोदितो राजसिंहेन मुनिर्वाक्यमभाषत द्वन्द्वैहेतत् प्रवक्तव्यम् हितं वै यद्यवेक्षसे यः शृणोति निरीक्षेद्वा स बध्यो भविता तव भवेद् वै मुनिमुख्यस्य वचनं यद्यवेक्षसे तथेति च प्रतिज्ञाय रामो लक्ष्मणमब्रवीत् द्वारि तिष्ठ महाबाहो प्रतिहारं विसर्जय समे बध्यः खलु भवेत् वाचं द्वन्द्वसमीरितं ऋषेर्मम च सौमित्रे पश्येद्वा शृणुयाच्च यः ततो निक्षिप्य काकुत्स्थो लक्ष्मणं द्वारि संग्रहम् तमुवाच मुने वाक्यं कथयस्वेति राघवः तत्ते मनीषितं वाक्यं येन वासि समाहितः कथयस्वाभिशङ्कस्त्वं ममापि हृदि वर्तते। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये उत्तरकाण्डे 300तमः सर्गः।